नमो नमः। सर्वत्र संस्कृतमिति कार्यक्रमे भवतां सर्वेषां हार्दं स्वागतं। बान्धवाः, अद्य वयं गच्छामः उत्कलराज्यस्य बरगडजनपदं। बान्धवाः, धनुयात्रानिमित्तं बरगडजनपदस्य प्रसिद्धिः विश्वस्तरे वर्तते। धनुयात्रा समये एका वस्त्रप्रदर्शनी स्थापिता अस्ति। तत्र अहं विशेषरूपेण यद् दृष्टवान्, आगच्छन्तु तद् दर्शयामि। बान्धवाः, हस्तशिल्पक्षेत्रे अपि बरगडजनपदस्य प्रसिद्धिः वर्तते। सम्बलपुरी वस्त्राणां निर्माणक्षेत्रे अस्य जनपदस्य योगदानम् अत्यन्तं महत्त्वपूर्णं वर्तते। अद्य अहं दर्शयिष्यामि सम्बलपुरी शाटिकासु कथं संस्कृतश्लोकाः लिखिताः सन्ति, अर्थात् शाटिकायां संस्कृतश्लोकानां कथं लेखनम् अस्ति। आगच्छन्तु, अहं दर्शयिष्यामि। बान्धवाः, अत्र पश्यन्तु, मातुः सरस्वत्याः अत्र वन्दना वर्तते। वीणापुस्तकरञ्जितः हस्ते भगवती भारतीदेवी नमस्ते। अधः अपि या कुन्देन्दुतुषारहारधवला सर्वं लिखितमस्ति। अत्र पश्यन्तु, भगवतः जगन्नाथस्य अत्र श्लोकः वर्तते। अत्र पश्यन्तु, एकं सुन्दरं सुभाषितं लिखितमस्ति। एतदपि अहमत्र वदामि, संस्कृतश्लोकाः मन्त्राः च अत्र लिखिताः सन्ति इति कारणेन एतासां शाटिकानां मूल्यमपि अधिकं वर्तते।